तस्य बाधाय तेन भवति नृपमातरः तस्मारङ्गमावो यस्य क्षयाय जिन्वत आपो जनयता जनः कलशोदकेन स्नापयामि। ओम मधुवातारुतायते मधुक्षरन्ति सिन्धवः माकिन्नस्पोषधीः मधुनक्षमुदोदति मधुमात्पार्थिवगम्रजनः मधुर्जौरस्तु नः पिता मधुमामे वनस्पतिर्मधुमागम् अस्तु सूर्याः माद्भिर्गावो भवन्तु नः। श्रीवरलक्ष्मीदेव्यै नमः। मधुना स्नापयामि। चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तामावाहजातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमज्जां हस्तिनादप्रबोधिनीं श्रियं देवीमुपास्महे श्रीमादेवी जुषतां कांसोऽस्मितां हिरण्यप्राकारमार्गां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियम् चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवदुष्टां तां पद्मिनीं शरणमहं प्रपद्ये अलक्ष्मीर्गेणस्य तां त्वां वृणे आदित्यवर्णे तपसो द्विजातो वनस्पतिश्चव वृक्षोदबिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाच्च भार्या अलक्ष्मीः उपैतुमां देव सखा कीर्तिं च मणिना सह प्रादुर्भूतोऽस्मिन् राष्ट्रेऽस्मिन् कीर्तिं ददातु मे सौन्दर्यमुख्य अलङ्कारं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां विदद मे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां करीषीम् ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियम् मनसः महाभूमिं पशूनां रूपमन्यस्य मयि श्रीश्रियतां यशः कर्तमेव प्रजाभूता मयि सम्भवतद्धमा श्रियं वासय मे कुले मातरं पद्महारिणीम् आपस्सृजन्तु सिद्धानि सिद्धिर्वासय मे कुले मित्रदेवी मातरं श्रियं वासय मे कुले